व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः सर्वे जिज्ञासवः छात्राः सर्वेपि सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः सर्वेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। एवं अयौज इति माहेश्वरसूत्रविषये विचारः प्रचलति साम्प्रतम्। ह्यस्तने इमानि संध्याक्षराणि तपराणि वा उपदिश्येरन् अत एत ओतंग ऐत औत च इति अतपराणि वा यथा न्यासम् इति प्रश्नः आसीत्। तत्र तपरोपदेशेन को दोषः कश्च लाभः इति विषये विचारः सञ्जातः। तत्र तपरकरणेन किं न भवितुमर्हति अतपरेण कुत्र दोषः भवति, तत्र दोषः दत्तः। यत्र प्लुतादिषु अज विधिः न प्राप्नोति अथ च प्लुतसंज्ञा न सिद्ध्यति एवं रूपेण कश्चन दोषः तपरकरण विषये दत्तः वर्तते। अतः अत्र भगवान् भाष्यकारः स्वीकरोति सन्तु तर्हि अतपराणि, अर्थात तत्र तपरकरणस्य आवश्यकता नास्ति, यथा न्यासमेव सूत्रद्वयं स्वीकरणीयम् एवं ऐ औज इति रूपेण। तत्रापि कश्चन दोषः भवति। अतपर एच इघ्रस्वादेशे, अतपर एच इघ्रस्वादेशे इति वार्तिकम्। यदि अतपराणि एच इघ्रस्वादेशे इति वक्तव्यम्। अर्थात यदा अतपराणि एव उपदिश्यन्ते तर्हि एचः ह्रस्वादेशे एचः इग् भवति, एवं रूपेण एच इघ्रस्वादेशे इति सूत्रस्य कर्तव्यता भवति। तपराणि चेत् तेषाम् उपदेशः भवति तपरत्वेन, तर्हि एतत् सूत्रस्य आवश्यकता न भवति इति कश्चन दोषः अत्र दत्तः। एतस्य किं प्रयोजनम् इति विषये यः प्रश्नः भगवतः भाष्यकारस्य, तस्मिन् विषये भाष्यकारः एव समादधाति। एचः ह्रस्वादेशशासनेषु अर्ध एकारः अर्ध ओकारो वा मा भूत् एतदर्थम् एच इघ्रस्वादेशे सूत्रं वर्तते इति समाहितम्। अर्थात एच इघ्रस्वादेशे इति सूत्रं न स्यात्। ह्रस्वादेशशासनेषु ह्रस्वादेशविधान एचः ह्रस्वादेशविधाने तत्र एचः स्थाने अर्ध एकारः स्यात्, अर्ध ओकारः स्यात्। तर्हि ह्रस्वत्वं नाम एकमात्रिकत्वम्। ये एचः सन्ति ते द्विमात्रिकाः सर्वे। अतएव एच तत्र एचां 12 भेदाः भवन्ति, तेषां ह्रस्वत्वाभावात्। एचामपि 12 तेषां ह्रस्वाभावात् इति उल्लिखितं वर्तते। तेन
एकमात्रिकः भागः अर्थ एकारः अर्धोकारः अर्थ ऐकारः अर्थ औकारः तस्य स्थाने तत्र एते एव स्युः ह्रस्वत्वेन। अतएव अत्र भाष्यकारः कथयति एचः ह्रस्वादेशशासनेषु अर्थ एकारः अर्धोकारो ममाभूत् एतदर्थम् एच इघ्रस्वादेशे इति सूत्रम् आवश्यकं भवति तादृशं नियमानाय। तदा उच्यते ननु च यस्यापि तपराणि तेनापि एतत् वक्तव्यम्। अर्थात ये अत्र तपरं कुर्वन्ति तेषां मतेपि एचः ह्रस्वादेशशासने तत् अर्ध एकारः अर्धोकारो भविष्यति स न भवेत् एतदर्थम् एच इघ्रस्वादेशे इति सूत्रम् आवश्यकं भवति। अत्र कश्चन शोभनः विचारः भगवता भाष्यकारेण विहितः। इमौ एचौ समाहारवर्णौ मात्रा अवर्णस्य मात्रे इवर्णो वर्णयोः। अत्र विचारः एवं भूतः तत्र पाणिनीयशिक्षायामपि आगतः। तत्रापि तथैव विचारितं वर्तते यत् एकारे ओकारे च एकमात्रा अवर्णस्य एकमात्रा तत्र एका मात्रा भवति इवर्णस्य उवर्णस्य एवं रूपेण तत्रापि कश्चन विचारः कृतः वर्तते। तत्र एकं पद्यम् उल्लिखितं वर्तते। तत्रैव कथयामि तावत् एवम् अस्ति। तत्र तत्रोक्तं वर्तते यत्र अर्धमात्रा तु कंठ्या स्यात् ऐकारो कार्योर भवेत्। तो ऐकारो कार्योर भवेत्। ओकारो एकारौ कार्योर मात्रा तयोर विवृत संवृतम् इति तत्र उल्लिखितमस्ति। यद्यपि तत्र कश्चन पाठभेदः तत्र एकारे ऐकारे च अर्धमात्रा आकारस्य सार्धैकमात्रा तत्र ईकारस्य कथिता वर्तते। क्वचित् तत्र ओकारे औकारे च तत्र एकमात्रा आकारस्य एकमात्रा उकारस्य कथिता वर्तते। अयमपि पाठः वर्तते। अथ च अयमपि पाठः वर्तते ऐकारौकारयोः अर्धमात्रा पूर्वभागस्य उत्तरभागस्य सार्धैकमात्रा एकारे ओकारे च एकमात्रा अवर्णस्य
एकमात्रा इवर्णो वर्णयोः वर्तते एवं रूपेण तत्र पाठः कश्चन वर्तते। भाष्यानुसारेणापि तथा वक्तुं शक्यते। ऐश्चश्चोत्तरभूयस्त्वात् इति भाष्यकथनात् अत्रापि ऐकारौकारयोः तत्र अर्धमात्राकारस्य सार्धैकमात्रा इवर्णस्य उवर्णस्य वर्तते वक्तुं शक्यते। स एव कश्चन पक्षः अत्र भाष्यकारेण विचारितः वर्तते। तत्रोच्यते इमौ ऐचौ समाहारवर्णौ। समाहारवर्ण इत्युक्ते इकार अकार इकारौ अकार उकारौ आदाय अत्र ए इत्यस्य ऐ इत्यस्य ओ इत्यस्य औ इत्यस्य स्थितिर्भवति। अतएव एतानि संध्यक्षराणि कथ्यन्ते। अत्र समाहार इत्यस्य शब्दस्य किं तात्पर्यं? समाहार इत्युक्ते अत्र समाहार द्वन्द्वसमासः नास्ति। समाहार नाम तत्र समूहः वर्णसमूहः भवति। आ इ इति वर्णसमूहम् आदाय तत्र ए वर्णस्य ऐ वर्णस्य स्वरूपं स्थाप्यते। इ उ इति वर्णसमुदायमादाय ओ वर्णस्य औ वर्णस्य स्वरूपं स्थाप्यते। अत्र स्वरूपं कथं भवति इत्युच्यते इमौ ऐचौ समाहारवर्णौ मात्रा अवर्णस्य मात्रा इवर्णो वर्णयोः इति अनेन ज्ञायते। एकमात्रा वर्णस्य भवति, एकमात्रा च ऐकारे अवर्णस्य इवर्णस्य औकारे तत्र उवर्णस्य एवं रूपेण तत्र समायते। कदाचित् इवर्णौ वर्णौ तो तत्र किं स्यात्? तयोर्ह्रस्वादेशशासनेषु यदा तत्र एच इघ्रस्वादेशे इति सूत्रेण एचः स्थाने ह्रस्वादेशः भवति चेत् इदं सूत्रं न स्वीक्रियते। तर्हि ह्रस्वादेशशासनेषु कदाचित् अवर्णः स्यात्, काचित् इवर्णः स्यात्। एकारे ऐकारे ओकारे औकारे कदाचित् अवर्णः स्यात्, कदाचित् उवर्णः स्यात्। एवं रूपेण तत्र दोषः स्यात्। स दोषः न भवेत् इति कृत्वा एचिग्रस्वादेशे इति सूत्रं स्वीक्रियते। तेन एतः स्थाने ह्रस्वादेशशासनेषु सर्वत्र अवर्णस्यैव विधानं भवति, इवर्णस्य उवर्णस्य विधानं न भवति। इवर्णस्य तत्र न एवं न, तत्र इवर्णस्य उवर्णस्य विधानं भवति, अवर्णस्य विधानं न भवति इति तत्र समाधानं भवति अनेन। अत्र कश्चन नूतनः विचारः भगवता भाष्यकारेण अत्र उपस्थापितः। प्रत्याख्यायते एतत् ऐश्चश्चोत्तरभूयस्त्वादि। अर्थात् ऐचश्चोत्तरभूयस्त्वात् इति एतस्य कथनस्य आवश्यकता एव नास्ति। एतत् वाक्यं विनैव तत्र कार्यसिद्धि भवितुमर्हति। यतोहि तस्य तादृशं स्वरूपं वर्तते एव। अत्र अर्धमात्रा अवर्णस्य सार्धमात्रा इवर्णो वर्णयोः अत्र एचस्य उत्तरभूयस्त्वात् एतस्य कथनस्य आवश्यकता नास्ति। कथं नास्ति? एतस्मिन् विषये तत्र स्वयमेव कैयटः प्रतिपादयति भूयसा च व्यपदेशो मल्लग्रामवत् इतिकारोकारयोर्भविष्यतः। तात्पर्यं किमस्ति? यस्य स्वरूपस्य उपस्थितिः भूयसी भवति
तस्यैव प्राधान्यं भवति। यथा मल्लग्राम इत्युक्ते तत्र ये तस्मिन् ग्रामे वसन्ति सर्वे मल्लाः न भवन्ति, किन्तु अधिकाः मल्लाः वर्तन्ते इति कृत्वा तत्र मल्लग्रामः इति संज्ञा कथञ्चित् जायते। अत्रापि एचः स्थाने यदा ह्रस्वविधानस्य आवश्यकता भवति तदा येषां स्वरूपं तत्र अधिकं भवति तेषामेव विधानं स्यात्। अतः ऐचश्चोत्र भूयस्त्वात् इति वाक्यं विनैव अत्र इकारस्य उकारस्य विधानं स्वयमेव स्यात् भूयस्त्वात् मल्लग्राम इति वत्। फलतः अत्र ऐचश्चोत्र भूयस्त्वात् इति कथनस्य आवश्यकता नास्ति। एवं तत्र भगवता भाष्यकारेण यत् प्रतिपादितं तस्य तात्पर्यं कैयटेन अत्र उपस्थापितम्। भगवान् भाष्यकारः पुनः अपि अत्र विचारयति, यदा प्रत्याख्यानमेव भवति तर्हि ऐचश्चोत्र भूयस्त्वात् इत्यस्यैव केवलं प्रत्याख्यानं किमर्थम्? अपरमपि एकं वाक्यं तस्यापि प्रत्याख्यानम् आवश्यकं भवति। किञ्च तत्रोच्यते यदि प्रत्याख्यानपक्षः इदमपि प्रत्याख्यायते सिद्धमेघः संस्थानत्वात्। तो सिद्धमेघः संस्थानत्वात् इति यत् कथनं वर्तते तत्रापि यतोहि एकारे ओकारे च अर्धमात्राकारस्य सार्धमात्रा इकारोकारयो एवं नास्ति। तत्र एकमात्रा आकारस्य एकमात्रा इकारोकारयोः एवं रूपेण कश्चन निर्णयः तत्र सञ्जातः वर्तते। एतस्यापि आवश्यकता नास्ति। कथं? तत्र उत्तरस्य भूयस्त्वात् या तत्र उत्तरस्य प्राधान्यत्वात् तत्रापि यद्यपि कंठतालु एकारोकार एकारैकारयोः स्थानं भवति, तत्रापि तालुस्थानस्य प्राधान्यात् अत्र एकारः तालव्यः ओकारः ओष्ठ्यः इत्युच्यते। अनया रीत्या तत्र एकारस्य स्थाने तालुस्थानिकः इकारः, ओकारस्य स्थाने ओष्ठस्थानिकः उकारः भविष्यति स्वयमेव। फलतः सिद्धमेघः संस्थानत्वात् इति वाक्यस्यापि आवश्यकता नास्ति। एवं रूपेण कश्चन विचारः तत्र सञ्जातः। भगवान् भाष्यकारः पुनः अपि तत्र कथयति, ननु चेङः संस्थानतरौ अर्ध एकारः अर्ध ओकारः। अत्रोच्यते सिद्धमेघः संस्थानत्वादि कृत्वा तत्रापि अर्ध एकारः अर्ध ओकारः तत्र भविष्यति। किमर्थं तत्र सिद्धमेघः संस्थानत्वादि इत्यस्य आवश्यकता? अर्थात सिद्ध ने एवं तत्र सिद्धमेघः संस्थानात् इति नोच्यते तर्हि एच इघ्रस्वादेश इति प्रसंगे अत्र अर्ध एकारः अर्ध ओकारः अत्र स्यात्। भगवान् भाष्यकारः कथयति न तौ स्तः अर्ध एकारस्य स्थितिर्नास्ति अर्ध ओकारस्य स्थितिर्नास्ति, द्विमात्रिकः एव एकारः ओकारः ऐकारः औकारः एते सर्वे सन्ति द्विमात्रिकाः एव, तेषामेव विधानं स्यात्। अत्र प्रमाणं किम्? यत्र अर्ध एकारः अर्ध ओकारः अर्ध ऐकारः अर्ध औकारः एते वर्णाः न सन्ति, तत्र प्रमाणं भवति यदि तौ स्यातां तौ एव अयम् उपदिशेत। अर्थात् अर्ध एकारादीनां तत्र सत्ता स्यात्, अत्र सत्ता विषये तत्र चिन्तनं वर्तते।
तर्हि तेषामेव उपदेशः स्यात्। इत्थं कथम् उच्यते तेषामेव उपदेशः स्यात्? आचार्यः महेश्वरः तेषाम् उपदेशं कुर्यात् इति कथम् उच्यते? एतस्य कारणमिदमस्ति, तत्र प्राथम्यस्य अनादरात् इति कश्चन नियमः। यः प्रथमः भवति तस्य अनादरं न भवति। यथा अयुण् हृल्रिक् इत्यत्र एकमात्रिकः अकारः, इकारः, उकारः, ऋकारः, लृकारः एते सर्वे उपदिष्टाः सन्ति। यतोहि तत्रैव प्राथम्यं वर्तते। ह्रस्वे अकारे, ह्रस्वे इकारे, ह्रस्वे उकारे, ह्रस्वे ऋकारे, लृकारे च तत्र प्राथम्यं वर्तते तेषाम् उपदेशः। एवमेव चेत् तत्र अर्थ एकारः, अर्थ ओकारः, अर्थ ऐकारः, अर्थ उकारः एतेषामपि सत्ता चेत् स्यात्, तत्र प्राथम्यात् एतेषामेव उपदेशः तत्र भवेत्, न तु द्विमात्रिकानाम् ए ओ ऐ औ इत्यादीनां तत्र उपदेशस्य। अनेन ज्ञायते तेषां सत्तैव नास्ति इत्येव रूपेण प्रतिपाद्यते। अतः भगवान् भाष्यकारः कथयति यदि तौ स्यातां तौ एव अयं नाम महेश्वरः उपदिशेत्, तेषाम् उपदेशं कुर्यात् इत्यर्थः। तत्रोच्यते एवं तु नास्ति, एतेषां सत्ता तु विद्यते एव। यदा विद्यते तेषाम् उपदेशः अपि करणीयः स्यात्, अथवा न कृतं तत्र किं कारणम्? तत्र प्रश्नः भवति, कुत्र एतेषाम् उपदेशः वर्तते? भगवान् भाष्यकारः उदाहरति, ननु भो छन्दोगानां सात्यमुग्रिराणायनीयाः अर्ध एकारम् अर्धम ओकारम चाधीयते। अर्थात ये सामवेदिनः सन्ति, तेषां काचित् शाखा भवति सामवेदस्य, सात्यमुग्रिराणायनीया शाखा। तस्यां शाखायां ये शाखाध्यायिनः वैदिकाः सन्ति, ते अर्थम एकारम अर्थम ओकारम च अधीयते, तेषाम् अध्ययनम् एते कुर्वन्ति। मन्त्रोऽपि तथा वर्तते। सुजाते एष्वसूदृते, अत्र एष्व इति उच्चारणं, ह्रस्वम् उच्चारणं भवति एकारस्य। अध्वर्यो ओद्रभिः सुतम्, अत्र ओद्रिभिः इत्युच्यमाने ओद्रिभिः इति कथयन्ति, ह्रस्वम् उच्चारणं कुर्वन्ति। तो ह्रस्वम् उच्चारणम् एवमेव अग्रेपि शुक्रं ते एन्यदन्यजतं ते एन्यत, अत्र एन्यत् इत्यत्र एन्यद्यजतं ते यन्यत्, अत्र एकारस्य ह्रस्वम् उच्चारणं भवति, दीर्घम् उच्चारणं न भवति। किमर्थम्? यतोहि तत्र ह्रस्वस्य एकारस्य ओकारस्य सत्ता वर्तते, अतएव तादृशम् उच्चारणं तैः क्रियते। चेत् एतेषां सत्ता न स्यात्, उच्चारणमपि तादृशं स्यात्, तेन ज्ञायते। अर्थात् अत्रापि एच् ग्रस्वादेशे कर्तव्ये, एचः स्थाने ह्रस्वस्य एकारस्य, ह्रस्वस्य ओकारस्य, ह्रस्वस्य ऐकारस्य, औकारस्य च विधानं स्यात्, तद्विधानं न भवेत् इति कृत्वा एच इग्रस्वादेशे इति सूत्रं तत्र कृतं वर्तते। भगवान् भाष्यकारः समाधाति एवं न पार्षदकृतिरेषा तत्र भवतां नाम सात्यमुग्रिराणायनीयाः शाखाध्यायिनः ये सन्ति, तेषां परम्परायां केवलं तेष्वेव मन्त्रेषु ह्रस्वस्य एकारस्य ओकारस्य च पाठः वर्तते। अन्येषु मन्त्रेषु अन्येषु च वेदेषु ह्रस्वस्य एकारस्य ओकारस्य कुत्रापि पाठः नास्ति, न च तथा अध्ययनं भवति। तस्माद्धेतोः ह्रस्वस्य एकारस्य, ह्रस्वस्य ओकारस्य, ऐकारस्य, विकारस्य वा सत्तैव नास्ति।
यदा सत्यैव नास्ति तदा तेषां विधानमपि न स्यात्। अतः एतस्य सूत्रस्य आवश्यकता नास्ति इति भगवता भाष्यकारस्य प्रतिपादनम्। अतः भगवान् भाष्यकारः प्रतिपादयति पार्षदकृतिरेषा तत्र भवताम् नैवं हि लोके न चान्यस्मिन् वेदे अर्थ एकारः अर्थ ओकारः अस्ति। अन्यस्मिन् वेदेपि न च कुत्रापि लोके सर्वत्र लोके एकारस्य ओकारस्य ऐकारस्य उकारस्य द्विमात्रिकमेव उच्चारणं भवति। अन्येषु वेदेषु यथा अस्माभिः उक्तम् एतान् मन्त्रान् विहाय अन्येषु मन्त्रेष्वपि तत्र यः पाठः एकारादीनां सः द्विमात्रिकः एव पाठः वर्तते, एकमात्रिकः नास्ति। एकमात्रिकः केवलम् एतेषु मन्त्रेषु यथा भगवता भाष्यकारेण अत्र प्रतिपादितम्। आयुष्यत् अन्येषु केषुचित् मन्त्रेषु स्यात् परम्परायां तादृशरूपेण तस्य उच्चारणस्य सत्त्वात्। यतोहि वेदविषये परम्परा एव प्रमाणत्वेन गृह्यते। एतदर्थं तत्र अर्ध एकारस्य अर्थ ओकारस्य सत्तायाः अभावात् अत्र तन्न स्यात्। एतदर्थम् अत्र तपरकरणं तत्र आवश्यकं भवति इति तत्रोच्यते। अपि च अपरूपी दोषः स्यात् तपरकरणविषये। एकादेशे दीर्घग्रहणं यत्र एकादेशः करणीयः स्यात् तत्र दीर्घग्रहणं करणीयं। कुत्र यथा आद्गुणः दीर्घः वृद्धिरेचि दीर्घः अत्र दीर्घग्रहणस्य आवश्यकता भवति। अवर्णादेश पूर्वपरयोः एको गुण एकादेशः स्यात् स च दीर्घः भवति। अवर्णात् एचि परे पूर्वपरयोः वृद्धिरेकादेशः स्यात् स च दीर्घः भवति। एवं रूपेण तत्र विचारः करणीयः। अतः भगवान् भाष्यकारः कथयति यदा तपरकरणं न क्रियते तदा एकादेशे सर्वत्र दीर्घग्रहणस्य आवश्यकता भवति। अन्यथा किं स्यात्? आन्तर्यात् ह्रस्वस्य स्थाने ह्रस्वः एव स्यात्, प्लुतो वा स्यात्। यतोहि अत्र ह्रस्वः तु न स्यात्, यतोहि तत्र परन्तु प्लुतः स्यात्। कथं प्लुतः स्यात्? स्थानेन्तरतमः इति न्यायेन। अतएव अत्र भगवान् भाष्यकारः प्रतिपादयति किं प्रयोजनम्? आन्तर्यतः त्रिमात्र चतुर्मात्राणां स्थानिनां त्रिमात्र चतुर्मात्रा वा चतुर्मात्रा मा भूवन् इति। यथा खट्वा इन्द्र, खट्वा इन्द्र, खट्वा इत्यत्र आकारः द्विमात्रिकः, इन्द्रः इत्य इकारः एकमात्रिकः। उभयोः स्थाने प्रमाणकृत आन्तर्यमादाय स्थानान्तरतमः इति सूत्रसहकारेण अत्र यः गुणः भविष्यति स त्रिमात्रिकः स्यात्। अतः खट्वेन्द्र अत्र एकारः त्रिमात्रिकः स्यात्। एवमेव खट्वा उदकम् इत्यत्र खट्वा इत्यत्र आकारः द्विमात्रकः, उकारः एकमात्रकः। अत्रापि यः ओकारः गुणः स्यात् स त्रिमात्रिकः स्यात्। एवमेव खट्वा ईशा, अत्र खट्वा घटकः आकारः दीर्घः द्विमात्रिकः, ईशा घटके ईकारः द्विमात्रिकः। आन्तर्यतः प्रमाणकृत आन्तर्यमादाय तत्रापि यः दीर्घः स्यात् स चतुर्मात्रिकः एकारः स्यात्। एवं खट्वा ऊढ इत्यत्र चतुर्मात्रिकः ओकारः स्यात् गुणत्वेन। तो अत्र त्रिमात्रिकाः चतुर्मात्रिकाः न भवन्तु, द्विमात्रिकः दीर्घः एव गुणः स्यात्। एतदर्थम् अत्र दीर्घग्रहणं करणीयम्। एवमेव तत्र वृद्धिविषये खट्वा एलकः खट्वैलकः, खट्वा ओदनः खट्वौदनः, खट्वा ऐतिकायनः खट्वैतिकायनः, खट्वा औपगवः खट्वौपगवः इत्यत्रापि चतुर्मात्रिकः
ऐकारः औकारः वृद्धित्वेन स्यात् स न भवेत् इत्यर्थं वृद्धिरेचि दीर्घः एवं रूपेण कश्चन न्यासः करणीयः इति अतपरकरणे दोषः दत्तः वर्तते। भगवान् भाष्यकारः विचारयति तत्तर्हि दीर्घग्रहणं कर्तव्यं यतो हि प्रतिपादनेन इत्थं प्रतीयते एव यत् दीर्घग्रहणं विना अत्र विधानं शोभनं न स्यात् तथा दीर्घग्रहणं करणीयं वा अथवा कश्चन अन्यः तर्कः येन दीर्घग्रहणस्य आवश्यकता न भविष्यति इति धिया अत्र एतत् कथनं वर्तते तर्हि दीर्घग्रहणं कर्तव्यं वा भाष्यकारः कथयति न कर्तव्यं तर्हि कथं तत्र चतुर्मात्रिकाः त्रिमात्रिकाः न स्युः इत्येव प्रश्नः भवति। भगवान् भाष्यकारः तस्य विषये प्रतिपादयति उपरिष्टात् योग विभागः करिष्यते। उपरिष्टात् अर्थात् आद्गुणः वृद्धिरेच इति सूत्राभ्यां प्राक् यत् सूत्रं वर्तते आकाशवर्णे दीर्घः इति सूत्रं तत्र योग विभागः भविष्यति। एकः योगः आकाशवर्णे द्वितीयः योगः दीर्घः आकाशवर्णे च एकादेशः भवति स च दीर्घः भवति दीर्घः इति तत्र द्वितीय तत्र योगात् अयम् अर्थः भविष्यति। अतएव भगवान् भाष्यकारः आकाशवर्णे इति एको भवति एकः नाम एकादेशः तो एकः पूर्वपरयो इत्यस्य अधिकारः वर्तते तो आकाशवर्णे एकः भवति एकः नाम एकादेशः भवति कथं भूतः स एकः द्वितीय योगः दीर्घः अर्थात् दीर्घस्य सः एकादेशः दीर्घः भवति तो यह सा एकः पूर्वपरयो इत्येवं निर्दिष्टः अनेन किम् आयातम् एकः पूर्वपरयो इति सूत्रस्य इति अधिकारसूत्रम् अनन्तरम् आकाशवर्णे दीर्घः आकाशवर्णे च पूर्वपरयोः एकादेशो भवति आकाशवर्णे दीर्घः अत्र योगद्वयं प्रथमः योगः आकाशवर्णे इति योगः द्वितीयः योगः दीर्घः इति योगः तो आकाशवर्णे च पूर्वपरयोः एकादेशः भवति स च एकादेशः दीर्घः भवति द्वितीययोगस्य अर्थः प्रतिपाद्यते प्रथमयोगस्य अनन्तरं तस्यैव दीर्घस्य अत्रापि अनुवृत्तिर्भविष्यति आद्गुणः इति सूत्रेपि अनुवृत्तिर्भविष्यति वृद्धिरेच इति सूत्रेपि अनुवृत्तिर्भविष्यति तेन स्वयमेव दीर्घस्य लाभः संजायेत दीर्घग्रहणस्य अतिरिक्ततया आवश्यकता नास्ति एवं भाष्यकारः प्रतिपादयति। अतः खट्वेन्द्रः खट्वोदकं खट्वेषा खट्वोढा खट्वैलका खट्वौदनः खट्वैतिकायनः खट्वौपगवः इत्यत्र कश्चन दोषः न भवति। भगवान् भाष्यकारः प्रतिपादयति विचारपरम्परायाम् इहापि तर्हि प्राप्नोति पशुविद्धं पचन्ति इति। पशु शब्दात् द्वितीयैकवचने पशुम् इत्यवस्थायाम् अमिपूर्व इति सूत्रेण पूर्वरूपं भवति तेन पशुमिति रूपं सिद्ध्यति। व्यदधादोक्ता प्रत्येकृते सति व्यदता इत्यवस्थायां गृहीज्या वैविधिक सूत्रेण संप्रसारणे सति विद्ध इति रूपं जायते। एवमेव पच धातोः झि प्रत्यये झोन्तः इति अन्तादेशे शपादिकार्ये सति प च अ अन्ति इत्यवस्थायाम् अतो गुणी सूत्रेण पररूपे कृते सति पचन्ति इति रूपं भवति। तो अत्र कः दोषः स्यात् अर्थापि अत्रापि दीर्घः यतो हि एतानि सर्वाणि कार्याणि तत्र एकः पूर्वपरयोः इत्यस्य अधिकारे सन्ति अत्रापि दीर्घः इत्यस्य अनुवृत्तिः स्यात् दीर्घः इति पृथक् योग विभाग स्वीकार्य तेन अत्राय पशुम् इत्यत्र दीर्घः स्यात् विद्यम् इत्यत्र संप्रसारणं दीर्घं स्यात् पचन्ति इति तत्र पररूपं दीर्घं स्यात् एवं अत्र दोषः भविष्यति दीर्घे सति
भगवान् भाष्यकारः प्रतिपादयति यत्र दोषः नास्ति नैष दोषः ये तावत् पशुमिति अमि इति यथा सिद्धम् अर्थात अमि पूर्वः इत्यत्र पूर्वरूपं सिद्धं कथं स्यात् तत्र दीर्घ कथं न स्यात् सः अयम् एवं सिद्धे सति यत् पूर्वग्रहणं तस्य एतत् प्रयोजनं यतोहि अमि पूर्वः इत्यत्र पूर्वः इति ग्रहणं कृतं वर्तते पूर्वरूपं स्यात् इति लिखितं वर्तते तो पूर्वरूपं स्यात् इत्युक्ते तत्र दीर्घग्रहणस्य आवश्यकता एव नास्ति यतोहि सः अयम् एवं सिद्धे सिद्धे सति यत् पूर्वग्रहणं तस्य एतत् प्रयोजनं यथा जातीयकः पूर्वः तथा जायतीयकः उभयोर् यथा स्यात् पूर्वरूपम् इत्युक्ते तत्र पूर्वपरयोः भागयोः यः पूर्वः भागः यादृशः वर्तते तत् सदृशः एव पूर्वपरयोः स्थाने एकादेशः भवति यथा पशु अम् इत्यावस्थायाम् अमि पूर्वः इति सूत्रं प्रवर्तते अत्र पूर्वः भवति ह्रस्वः उकारः तत् सदृशः यः ह्रस्वः उकारः स एव पशुघटकस्य उकारस्य अम् घटकस्य अकारस्य स्थाने तत्र भवति तेन पशुमिति रूपं सिद्ध्यति एवमेव विद्धम् इत्यत्रापि अत्रापि पूर्वग्रहणम् अनुवर्तते तो पूर्वग्रहणम् इत्यस्य अनुवर्तनात् अत्रापि तत्र पूर्वस्य यकार पूर्व तत्र यतोहि पूर्वं किं भवति यत्र यणत्वयं तत्र पूर्व परयणस्य तत्र संप्रसारणं भवति तस्य परे पूर्वस्य संप्रसारणः भावः तो व्यध्य इत्यत्र यकारस्य संप्रसारणं भवति यकारस्य संप्रसारणं किं स्यात् इकारः संप्रसारणं स्यात् तो तेन संप्रसारणे सति तस्य दीर्घः न भविष्यति पूर्वदेव तत्रापि इकारः एव भविष्यति विद्धम् इत्यत्र अथवा तत्रापि उच्यते आचार्य प्रवृत्तिर्ज्ञापयति न अनेन संप्रसारण दीर्घो भवति यदयं हलः उत्तर संप्रसारणस्य दीर्घं स्यात् हलः उत्तरस्य संप्रसारणस्य पृथक्तया दीर्घ विधानं सूत्रकारेण क्रियते तेन ज्ञायते यत् यत् संप्रसारणं भवति तत् ह्रस्वमेव भवति अर्थात यकारस्य स्थाने इकारः वकारस्य स्थाने उकारः रकारस्य स्थाने ऋकारः लकारस्थाने लृकारः एतानि वर्णानि संप्रसारणत्वेन यानि भवन्ति तानि सर्वाणि एकमात्रिकानि भवन्ति तत्र हल इति संप्रसार तत्र दीर्घ संप्रसारणस्य दीर्घग्रहणस्य विधानात् अन्यथा एतत् सूत्रं व्यर्थमेव स्यात् स्वयमेव तत्र दीर्घं संप्रसारणं स्यात् किमर्थम् एतत् सूत्रं तो एतत् सूत्रं व्यर्थं सत् प्रतिपादयति यत् एकमात्रिकः एव संप्रसारण रूपः आदेशः भवति द्विमात्रिकः न भवति अनेन ज्ञायते अतएव आचार्य प्रवृत्तिर्ज्ञापयति न अनेन संप्रसारणो दीर्घो भवति इति यदयं हलः उत्तरस्य संप्रसारणस्य दीर्घत्वं शास्ति पचन्ति इत्यत्रापि तथैव अतो गुणि पर इति यथा सिद्धम् अर्थात तो गुणि इति सूत्रेण अत्र पर रूपं सिद्ध्यति सोऽयम् एवं सिद्धे सति यद् रूपग्रहणं करोति पर रूपं तत्र रूपग्रहणं यत् करोति यतो हि स्वयमेव तत्र परस्य तत्र विधानं स्यात् तस्य किं प्रयोजनं यथा जातीयकं परस्य रूपं तथा जातीयकम् उभयोर्यथा स्यात् अर्थात यथा एकमात्रिकं द्विमात्रिकं अकार रूपम इकार रूपम उकार रूपम ऋकार रूपम लृकार रूपम वा यादृशं स्वरूपं परं तिष्ठति यतो यत्र परं किं स्यात् यतो गुणे इत्युक्ते वर्तते तत्र अकारः एकारः ओकारः एतानि त्रीणि एव अक्षराणि तत्र परे परे तत्र पराणि स्युः
तो तस्य यद रूपम आकार रूपम, अकार सदृशम रूपम, एकार सदृशम रूपम, ओकार सदृशम रूपम, तदेव उभयोः पूर्वपरयोः स्थाने भविष्यति इति परस्य यद् ग्रहणं क्रियते तेन अथ एव रूपेण जायते। अतएव यथा जातीकं परस्य रूपम अर्थात अकार रूपम, एकार रूपम, ओकार रूपम, तथा जातीकम अर्थात अकार रूपम, एकार रूपम, ओकार रूपम वा उभयोः, उभय अर्थात पूर्वपरयोः स्थाने यथा स्यात् यथा भवेत् तथा तत्र परस्य शब्दस्य ग्रहणम्। अथवा एवं वर्तते विधि नियम संभवे विधिरेव बलीया। अत्र नियमस्य प्राप्तिः विधेः प्राप्तिः। तो नियमेन तत्र कस्यचित् विधानं प्राप्यते, विधिना कस्यचित् विधानं प्राप्यते। तत्र विधिकृतं यद् विधानं तद् बलवत् भवति, नियमकृतं यद् विधानं तदपेक्षया बलवत् नास्ति इति एतस्याः परिभाषायाः तात्पर्यम्। तेन विधि नियम संभवे विधिरेव बलीयान् इति कृत्वा यादृशः विधि केनापि सूत्रेण विधीयते स विधिरेव तत्र बलवान् भविष्यति, तस्यैव विधानं स्यात्। तत्रोच्यते यदा एवं वर्तते एवं तर्हि इह तर्हि खट्वर्षो मालर्षै दीर्घवचनात् अकारः न अनन्तर्त्यात् इकार उकारौ न अत्रापि कश्चन दोषः। खट्वा ऋष्यः माला ऋष्यः इति तत्र सन्धिविच्छेदः। अत्र गुणः भवति। अत्र आद्गुणः इत्यत्र दीर्घस्य अनुवृत्तेः सत्वात् अत्रापि दीर्घः स्यात्। दीर्घवचनात् अत्र ह्रस्वः आकारः न स्यात् गुणत्वेन। अनन्तर्यात् अत्र एकारः औकारो न स्यात्। तर्हि किं स्यात्? अत्र प्रश्नः। अतएव भगवान् भाष्यकारः प्रश्नं विदधाति, तत्र को दोषः? उत्तरति विगृहीतस्यैव श्रवणं प्रसज्यते। अर्थात खट्वा ऋष्यः माला ऋष्यः इत्येव प्रयोगः स्यात्। खट्वर्ष्यः मालार्ष्यः इति प्रयोगः न स्यात्। अत्रोच्यते न ब्रूमः यत्र क्रियमाणे दोषः तत्र कर्तव्यमिति, किं तर्हि यत्र क्रियमाणे न दोषः तत्र कर्तव्यम्। तात्पर्यं किम् एतस्य वाक्यस्य? यत्र कुत्रापि अनुवृत्तिर्भवति तत्र स्वरितत्व प्रतिज्ञा क्रियते। तो स्वरितत्व प्रतिज्ञा विधानादेव अनुवृत्तिर्भवति। स्वरितत्व प्रतिज्ञा नाम किम्? यद्यपि एतस्य विचारः सिद्धान्तकौमुद्यां कृतः वर्तते, स्वरितेनाधिकारः इति सूत्रविषये। तो स्वरितत्व प्रतिज्ञानं विधानं भवति अनुवृत्त्यर्थम्, अधिकारार्थम्। यत्र स्वरितत्वं प्रतिज्ञायते तस्यैव अधिकारः अनुवृत्तिर्वा भवति। अधिकारः नाम किम्? अनुवृत्तिर्नाम किम्? यद्यपि अयं विचारः लघुसिद्धान्तकौमुद्यां तस्याः विचारसमये कृतः वर्तते सम्यक्तया, तथापि अत्रापि प्रतिपाद्यते। अधिकारो नाम तत्र उत्तरोत्तर सूत्रानुवृत्तिः इति उच्यते। अनुवृत्ति इत्युक्ते किम अधिकारस्थम यत् पदम या संपूर्णम अधिकार सूत्रम वा तत्र गच्छति, तत्रोच्चार्यते, कथं तस्य तात्पर्यम् आगच्छति इति विषये यदा विचारः भवति
तदा आयाति यद अधिकार सूत्रम वर्तते तस्य अधिकारस्य संपूर्ण सूत्रस्य वा तद्घटकस्य कस्यचित् पदस्य वा यत्र यत्र अधिकारः तत्तत्सूत्रेषु गच्छति स्वरितत्व प्रतिज्ञाबलात् तस्य तस्य सूत्रस्य तद्घटक पदार्थं युक्तं यद महावाक्यं संपद्यते तत्र शक्तिं बोधयति। एवमेव परिभाषा सूत्राणि तथैव विदधति। यथा इको यणचिति सूत्रं वर्तते। इको यणचिति सूत्रे संहिताम् इत्यस्य अधिकारः वर्तते। षष्ठी स्थाने योगः स्थानेन्तरतमः तस्मिन्निति निर्दिष्टे पूर्वस्य एतानि परिभाषा सूत्राणि अपि आगच्छन्ति तस्य वाक्यस्य साधुत्व स्वरूप विधानाय। तेन संहिता विषये अजव्यवहित पूर्वत्व विशिष्टस्य एकः स्थाने यण आदेशः भवति इति वाक्यं यत् संपद्यते महावाक्यं लक्ष्य संस्कारकं महावाक्यं तत्र एतानि परिभाषा सूत्राणि अधिकार सूत्राणि वा तत्र इत्थं बोधयन्ति यत् इको यणचि सूत्रस्य एतस्मिन् महावाक्ये शक्तिरस्ति। तो एतानि सर्वाणि तत्र तत्र वाक्य विषये तात्पर्यबोधकानि भवन्ति यतो हि शक्त्यैव अर्थबोधः। यस्य पदस्य वाक्यस्य वा यत्र शक्ति तस्मात् पदात् वाक्यात् वा तस्य अर्थविशेषस्य बोधः जायते इति सिद्धान्तः। अतः एतानि अधिकारसूत्राणि परिभाषासूत्राणि वा संज्ञासूत्राणि वा तत्र तत्र लक्ष्य संस्कारकं यद् महावाक्यं तस्य वाक्यविधाने एतानि तात्पर्यं बोधयन्ति शक्तिं बोधयन्ति। वस्तुतः तत्र यः बोधः तस्मात् सूत्रात् तत्तु तस्मात् महावाक्यादेव भवति इति तात्पर्यः। अनुवृत्तिरपि तादृशः एतस्य वाक्यस्य तत्र अनुवृत्तिर्जायते इति कृत्वा तद्वाक्यं तस्मिन् सूत्रे तत् घटक महावाक्यार्थबोधे तात्पर्यग्राहकं भवति इति तात्पर्यं वर्तते। एवमेव अत्रापि विचारणीयमस्ति। यत्र अत्र किम् अस्ति यत्र यत्र तस्य पदस्य लक्ष्य संस्कारक महावाक्य विधाने आवश्यकता भवति तत्रैव तस्मिन् वाक्ये सरितत्व प्रतिज्ञा विधानात् तस्य उत्तर सूत्रे अनुवृत्ति क्रियते। यत्र च लक्ष्य संस्कारक महावाक्ये तस्य पदस्य आवश्यकता नास्ति तत्र स्वरितत्व प्रतिज्ञा विधानं न क्रियते तस्य तत्र अनुवृत्तिर्न भवति तेन तत् पद घटित लक्ष्य संस्कारकस्य वाक्यस्यापि स्थितिर्न भवति अतः तत्र दोषः न जायते इति तात्पर्यं भवति। यत्र क्रियमाणे दोषः तत्र कर्तव्यं किन्तु यत्र क्रियमाणे न दोषः तत्र कर्तव्यम् इत्यर्थः। अर्थात् सर्वत्र अनुवृत्ति न भवति। अतएव लघु सिद्धांत कौमुद्यामपि तथा विहितं वर्तते यत् सूत्रेषु अदृष्टं पदं सूत्रान्तराद् अनुवर्तनीयं सर्वत्र एतस्यैव तात्पर्यं वर्तते। तो सूत्रेषु अदृष्टं पदम् अर्थात् लक्ष्य संस्कारकं यद् महावाक्यं वर्तते तत्र यद् एवं भूतं पदं यस्सूत्रे नास्ति मुख्ये सूत्रे
लक्ष्य संस्कार के, किंतु तस्य लक्ष्य संस्कारक संपूर्ण महावाक्य से संपत्तये तस्य पदस्य आवश्यकता वर्तते, तर्हि पूर्व सूत्रे यत् पदं तत् वर्तते तत्र स्वरितत्व प्रतिज्ञा विधानात् तस्य एतस्मिन् पदे अर्थ विधानात् तात्पर्य ग्राहकत्वेन स्वीक्रियते। एतच्च सूत्रं तत्पद घटितं स्वकीयं महावाक्यं यत् प्रतिपादयति तस्मिन् लक्ष्य संस्कारक महावाक्ये तस्य सूत्रस्य शक्ति स्वीक्रियते एवं स्वरूपम् आगच्छति। अतएव यत्र क्रियमाणे दोषः न तत्रैव तस्य अनुवृत्तिर्भवति। तो पशुम् इत्यत्र, विद्धम् इत्यत्र, पतन्ति इत्यत्र साधुत्व विधानाय यत् अमिपूर्वः गृहीत्या वै विधि इति सूत्रम् अथ च अतोगुणित सूत्रं चेत् तत्र अनुवृत्ति स्यात् दीर्घ इत्यस्य तत्र दोषः स्यात्। अतः तत्र अनुवृत्त्यर्थम् आकाशवर्णे दीर्घ इत्यस्य दीर्घ योग विभागे स्वरितत्व प्रतिज्ञैव न क्रियते। स्वरितत्व प्रतिज्ञायाः अभावात् तत्र अनुवृत्तिर्न स्यात्। अनुवृत्त्यभावात् तत्र तद् घटकं महावाक्यं न स्यात्। महावाक्याभावात् तादृशस्य महावाक्यस्य अभावात् तत्र प्रवृत्तिर्न स्यात्। अतः कश्चन दोषः न भविष्यति इति एतस्य तात्पर्यम् आगच्छति। तत्र उच्यते भवान् तु सामान्य रूपेण प्रतिपादितवान् यत्र क्रियमाणे दोषः तत्र न कर्तव्यः। किञ्चित् उदाहरणमपि तत्र देयम्। एवं भूतं स्थलं क्व वर्तते यत्र क्रियमाणे दोषः स्यात्, तदा उच्यते संज्ञा विधौ वृद्धिरादैच दीर्घः अदेङ्गुणा दीर्घः। अत्र दीर्घस्य ग्रहणे कश्चन दोषः नास्ति। अतः यत्र क्रियमाणे न दोषस्तत्र तु कर्तव्यम्। अर्थात आकाशवर्णे इति एकः योगः, दीर्घ इति एकः योगः। दीर्घ इत्यस्य अनुवृत्तेः सत्त्वात् अत्र अदेङ्गुणः वृद्धिराद अदेङ्गुणः तत्र आद्गुणः अथ च तत्र वृद्धिरेचि इति सूत्रे दीर्घ इत्यस्य अनुवृत्तिः भवतु। तद् घटकस्य लक्ष्य संस्कारक महावाक्यस्य सत्त्वात् तत्र दोषः न भवति। तत्र अनुवृत्तिः क्रियते स्वरितत्व प्रतिज्ञायाः सत्त्वात् यादृशं स्वरूपं पूर्वम् अस्माभिः व्याख्यातं तेन रूपेण तथा लक्ष्य संस्कारक महावाक्यं स्यात्। किन्तु अमिपूर्वः इत्यत्र गृहीत्या इति सूत्रे अतोगुणी इति सूत्रे तत्र दीर्घ इत्यस्य अनुवृत्तौ सत्यां तत्र दोषः स्यात्। अतः तत्र दीर्घग्रहणं न कर्तव्यम् इत्यर्थः। तो संज्ञा विधौ वृद्धिरादैः दीर्घः अदेङ्गुणः दीर्घः एव रूपेण करणीयः। अत्र एवं जातं यत् अत्र दीर्घग्रहणस्य आवश्यकता वर्तते। अन्यथा अतपरकरणे अर्थात तपरस्य अकरणे तत्र दोषः भविष्यति। वृद्धिरेच इति सूत्रे अदेङ्गुण तत्र आद्गुणः इति सूत्रे। तो अत्र सिद्धान्ततया किञ्चित् प्रतिपादनीयं वर्तते। कृत्वा भगवान् भाष्यकारः स्वयमेव आत्मानं पृच्छति तत्तर्हि दीर्घग्रहणं कर्तव्यं वा, अर्थात् तत्र अनुवृत्त्या दीर्घग्रहणं करणीयम्। आकाशवर्णे इति एकः योगः, दीर्घ इति योग विभागोऽपि स्वीकरणीयः किम् इति प्रश्नः। अत्र उच्यते न कर्तव्यम्। अत्र प्रश्नः भवति तर्हि ये दोषाः पूर्वं दत्ताः सन्ति तेषां निवारणं कथं स्यात्? कस्मात् एव आन्तर्यतः त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्रा आदेशाः न भवन्ति? कथं तेषां तत्र स्वरूपं स्यात्? तदा उच्यते तत्र न दोषः। तपरे गुणवृत्ति
अर्थात तत्र गुण संज्ञा विधायकम यत् सूत्रम वर्तते, वृद्धि संज्ञा विधायकम यत् सूत्रम वर्तते तत्र तपरकरणम वर्तते। अदें गुणः वृद्धिरादैच, वृद्धि आत ऐच, अत एं गुणः एवं रूपेण तथा तपरकरणः वर्तते, तपरकरणं वर्तते। अतएव तपरे गुणवृद्धि अर्थात गुणवृद्धि संज्ञा विषये तत्र तपरकरणं वर्तते। तो तपरकरणेन किं भवति? तत्र एकं सूत्रं वर्तते तपरस्तत्कालस्य, तः परः यस्मात् तात्परश्चोच्चार्यमाण समकालस्यैव संज्ञा स्यात्। अत्र तपरकरणं ननु च तः परः यस्मात् सोऽयं तपरः। अत्र प्रश्नः भवति, तपर इत्यत्र समासद्वयम्, एकः बहुव्रीहि समासः, अपरः तत्पुरुष समासः। तः परः यस्मात् इति एकः समासः, तात्परः तपरः इति द्वितीयः समासः। तो तः परः यस्मात् इत्युक्ते अत एंग, अत एंग आत ऐच। अत्र तः अत इत्यत्र तकारः, आत इत्यत्र तकारः, तस्मात् परः अत्र एंग इति वर्तते, ऐच इति वर्तते। तो यादृशम् उच्चारणं तस्य वर्तते, तो उच्चार्यमाणम् अत्र एंग बोध्यम् ए ओ इति, ऐच बोध्यम् ऐ औ इति। तो एतौ ए ओ वर्णौ ऐ औ वर्णौ उच्चार्यमाण समकालस्यैव संज्ञे भवतः। तेन द्विमात्रिकस्य एकमात्रिकस्य अकार नारायण एक द्विमात्रिकस्य एकारस्य ओकारस्य गुणसंज्ञा, द्विमात्रिकस्य ऐकारस्य औकारस्य वृद्धि संज्ञा भविष्यतः। तदा पुनः भवति अत्र अत एंग अदें गुणः इत्यत्र अकारोऽपि वर्तते, वृद्धिरादैच इत्यत्र आकारोऽपि वर्तते। तेन यत्र अकारः वर्तते तत्रापि तत्र आन्तर्यतः अन्येषां तत्र विधानं स्यात्। तदा उच्यते नेत्याह तादपि परः तपरः, अर्थात तत्र पंचमी तत्पुरुष समास हो जाए। तो तः परः यस्मात् तात्परः एवं रूपेण तत्र तात्परः इत्युक्ते तत्र एकारस्य ओकारस्य तस्य ग्रहणं भविष्यति। तः परो यस्मात् इत्यनेन अकारस्य आकारस्य च ग्रहणं भविष्यति। एवं तो तात्परः तकारात् परः, एकारः ओकारः, ऐकारः औकारः। तः परः यस्मात् अकारात् परः तकारः वर्तते, अकारः एकमात्रिकस्य बोधकः। तत्र अदें गुणः इत्यत्र वृद्धिराज इत्यत्र आकारः द्विमात्रिकस्य बोधकः एवं रूपेण तत्र जातः। तेन तात्परः तपरः इत्युक्ते एकारस्य ओकारस्य द्विमात्रिकयोः ग्रहणम्, ऐकारस्य औकारस्य द्विमात्रिकोः ग्रहणम्। तः परो यस्मात् इत्युक्ते तत्र ह्रस्वस्य आकारस्य अदें गुणः इत्यत्र दीर्घस्य आकारस्य तत्र वृद्धिरादैच इत्यत्र ग्रहणं भविष्यति। एवं रूपेण समासद्वयम् अत्र साध्यते। तदा उच्यते एवं तर्हि यदपि तादपि परः तपरः, तदा रिदोरप् इत्यत्रापि अत्र ऋकारेण रिदोरप्, ऋकारेण उकारेण ऋच्च उश्च इति ऋदु तयोः ऋदोः, अर्थात ऋकारस्य स्थाने उकारस्य, इकारान्तः यः शब्दः उकारान्तः यः शब्दः तत्र अप प्रत्ययः भवति। तत्र यु धातुः स्तु धातुः अदादिगणे पठितौ स्तः। तस्मात् हृदोरप् इति सूत्रेण अप्रत्यय कृते सति यवस्तवः इति प्रयोगो निष्पद्यतः। किन्तु लूय छेदने कूय पवने इति धातौ स्तः।
अत्र एतत्सूत्रस्य प्रवृत्तिर्न स्यात्। यतो हि लूय पुञ् इत्यत्र लू घटकः ऊकारः, पू घटकः उकारः दीर्घः भवति। अत्र हृदोः इत्यत्र ऋत् इत्यत्र यत् दकारः स तकारः एव। तेन तः परो यस्मात् इति व्याख्यानेन ऋकारेण केवलं ह्रस्वस्य ऋकारस्य तस्य सवर्णस्य ग्रहणं स्यात्, उकारेण च ह्रस्वस्य उकारस्य ग्रहणं स्यात्। अत्र च लू इत्यत्र पू इत्यत्र द्विमात्रिकः उकारः, तस्मात् अप्रत्ययस्य विधानं नैव स्यात्। अतः तपर्करणेऽपि अत्र एवं भूतः कश्चन दोषः आपतति, तस्य वारणं कथं स्यात् इति प्रश्नः। भगवान् भाष्यकारः कथयति नैवं तकारः, कस्तर्हि दकारः। अत्र तकारः नास्ति हृदः इत्यत्र, अपि तु दकारः वर्तते। तत्र प्रश्नः भवति किं दकारे प्रयोजनं, दकारस्य किं प्रयोजनं वर्तते। भगवान् भाष्यकारः पुनः पृच्छति तर्हि तकारे किं प्रयोजनं। यदि असंदेहार्थः तकारः दकारो, अथ मुक्सुखार्थः तकारः तर्हि दकारो, अर्थात अत्र संदेह निवृत्तये चेत् तकार ग्रहणं वर्तते, तेन दकारस्यापि तादृशं प्रयोजनं स्यात्। अथ केवलम् उच्चारण अर्थात् सम्यक् मुक्सुखार्थम् इत्यस्य नाम किं, सम्यक्तया तस्य उच्चारण सौकर्यं भवेत् इति कृत्वा तत्र तादृशं मुक्सुखार्थः तकारश्चेत् तर्हि दकारोऽपि वर्तते। एवं रूपेण अत्र तस्य विषये खण्डनं कृतम्। एतादृशं खण्डनं भवति न वा भवति। यतो हि अत्र तपर्करणस्य आवश्यकता चेत् तर्हि तपर्करणस्य किं स्वरूपं चेत् अत्र मुक्सुखार्थः स्यात्। अत तत्र अदेङ्गुणः अत्र तकारस्य मुक्सुखार्थत्वं कथं न भवति इति सर्वं वयं श्वः तत्र विचारयिष्यामः। अद्य समयाभावात् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।